ईशानां जगतोऽस्य वेङ्कटपतेर्विष्णोः परां प्रेयसी तद्वक्षस्थलनित्यवासरसिकां तत्क्षान्तिसंवर्धिनी पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्थां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवती वन्दे जगन्मातरम्। महालक्ष्म्यै नमो नमः। नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते शंख சக்கர கதாஹஸ்தே மகாலட்சுமி நமோஸ்துதே என்று அந்த பத்மாவதி தாயாரினுடைய திரு கல்யாண வைபவத்தை சேவிக்க பக்தர்களை அனைவரையும் வரவேற்கிறேன். பக்தர்களே, இன்று வெள்ளிக்கிழமை. அந்த பத்மாவதி தாயாருக்கு மிகவும் விசேஷமான நாளான வெள்ளிக்கிழமை அன்று அதோ திருச்சானூரிலிருந்து பத்மாவதி தாயாருடைய திரு கல்யாண வைபவத்தை நாம் SVBVC மூலியமாக சேவித்துக் கொண்டிருக்கிறோம். அதோ பத்மாவதி தாயார் தாமரை மாலையாலும் அலங்கரித்துக் கொண்டு அந்த சிம்மாசனத்திலே அந்த ஸ்ரீனிவாச பெருமாளை கரம் பிடிப்பதற்காக காத்து கொண்டு இருக்கிறாள் அந்த பத்மாவதி தேவி. அப்போ மாலையால் அலங்காரம் செய்து கொண்டு நமக்கெல்லாம் அற்புதமான காட்சி அருள் புரிந்து கொண்டிருக்கிறாள். இந்த கல்யாண உற்சவத்திலே ஸ்ரீனிவாசனை கரம் பிடிப்பதற்காக அந்த தாயார் தங்க சிம்மாசனத்திலே வீற்றிருக்கிறாள். பக்தர்களே, பாஞ்சராத்திர ஆகம விதிமுறைப்படி முதலில் சங்கல்ப மந்திரத்தை கூறினார் அர்ச்சகர் சுவாமி. பின்பு இதோ கலச பூஜை, விஸ்வக்சேனனின் ஆராதனை, சுத்தி புண்ணியாக வாச்சன கைங்கரியம் இந்த திரு கல்யாண வைபவத்திலே ஒன்றன் பின் ஒன்றாக தொடர உள்ளது. நாமும் கண் குளிர இந்த பத்மாவதி தாயாரினுடைய கல்யாண வைபவத்தை சேவிப்போம். இந்த தாயார் ஆனவள் சம்பத்களிலே அஷ்ட ஐஸ்வர்யங்களையும் கொடுப்பவள். அந்த அஷ்ட ஐஸ்வர்யங்களிலே எம்பெருமான் எப்படி தச அவதாரம் எடுத்து அனைத்து அவதாரங்களிலும் ஒரு ஒரு பெயரை வைத்துக் கொண்டாரோ அதே போல் இவள் கூட அஷ்டலக்ஷ்மிகளாக அவதாரம் எடுத்து பக்தர்களை அருள் பாலித்துக் கொண்டிருக்கிறாள்.
वृक्षेभ्यो वनस्पतिभ्यो अधिसम्भृतं तयाः अन्नैषमोऽब्जन्वत्तमरुतसज्ञारभाना अस्मज्ञस्ते त्वन्मयेतवोऽब्जं विष्मस्तं ते सुगृच्छतो इमामे अग्नयस्तागाधेनवस्वन्ते काच दश दश च शतं च सहस्रं च सहस्रं चायुतं जनयुतं च अर्बोधं जन्यार्बोधं च समुद्रश्च मध्यं चान्तश्च परार्धश्च एतामे अग्नयष्टागाधेन वस्वं समुद्रामुष्म्योके ऋतवस्थारता वृथा ऋतुष्ठास्थारता वृधाः घृतश्च्युतो मधुश्च्युतो विराजो नाम कामदुघा अक्षेयमाणाः समुद्रस्य त्वावकयाज्ञापरययामसे पावको अस्मभ्यज्ञ शिवो भवाम् हिमस्य त्वा जरायुणाज्ञापरययामसे पावको अस्मभ्यज्ञ शिवो भवाम् अपज्मन्नपावेतसेवातरणदेष्वाम् अग्नेः पित्तमपामासि मण्डो गिताभिरागहि सेमन्नो यज्ञं वा भगवार्नग् शिवं क्रुध्ये अपामिदन्ययनग् समुद्रस्य निवेशनम् अन्याग्यस्ते अस्मत्तापं दहेतयः पावको अस्मभ्यग् शिवो भव अग्नेः पावकरोचिषा मन्द्रया देवजिह्वया आदेवान् वक्षयक्षे च स नः पावकदे देवाग्ने देवा इह वः उपायज्ञ हविश्च नः पावकयायश्चितयन्त्या कृपाक्षमन्दरुचौषसो न भानुना पूर्वन्नयामन्नदशस्य नोरणाय घृणेन तादृशो नो अजराः नमस्ते हरसे शोचिषे नमस्ते अस्त्वर्चिषे अन्याग्नस्ते अस्मत्तापं दहेतयः पावको अस्मभ्यग् शिवो भवान् ऋषदेवेड्बारिषदेवेड्बानसदेवेड् स्वर्विदेवेड् ते देवा देवानां यज्ञयानाग् संवत्सरे नमुपा भागमासते आहुतादो हविषो यज्ञ अस्मिन् स्वयं पिबन्तु मधुनो घृतस्य ते देवा देवेष्वधे देवत्वमायिन्य ब्रह्माण पुर एतारो अस्य तेभ्यो नरते पवते धाम किञ्चन नते दिवो न पृथिव्या अधिस्नुषो प्राणदा अपानदा व्यानदा वर्चोदा परिभोक्ताः अन्याग्रस्ते अस्मत्तापं दहेतयः पावको अस्मभ्यग् शिवो भव अग्नस्तिग्मेण शोचिषाया सद्विश्वन्यत्रिणम् अग्निर्नो वनुदरयं ययमा विश्वा भुवनानि जुह्वदिशिर्होतान्यसेदत् पितानाः स आशिषा द्रवेणमिच्छमानः प्रथमच्छदवारां आविवेश यज्ञस्वेदासेदधिष्ठानामारम्भानं गतमश्रित्कथासेत् यतो भूमिं जनयन् विश्वकर्मा विद्यामोर्णोन्महिना विश्वचक्षाः विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतस्मात् संबाहुभ्यां धमादि सम्पतत्रैर्द्या वा भूमे जनयन् देवयकाः यज्ञस्वद्वनाङ्गौषवृक्षाशयतो या वा पृथिवे निष्ठतक्षोः
मनीषिणो मनसा पृच्छते दुदद्यदध्यतिष्ठत् भुवनानि धारयन् ताते धामानि परमानि यावमाया मध्यमा विश्वकर्मन्नुते माम् शिक्षा सखेभ्यो विषस्वधाव स्वयं यजस्वदन्वं प्रधानः वाचस्पतिं विश्वकर्माणमूतये मनोजुवं वाज अध्याहो वेमा स न विश्वानि हवनानि जोषद्विश्वशम्भो तवसे साधुकर्मा विश्वकर्मन् हविषा वावृधान स्वयं यजस्व पृथिवी मुदद्याम् मुह्यं वन्ये अभितः सपत्ना इहास्माकं मघवा सूर्यरस्तो विश्वकर्मन् हविषा वर्धनेन त्राता रवीन्द्रमकृणोरयुध्यं तस्मै विषसमानमन्तभूर्विनयमुद्रा विहव्यो यथा सत् चक्षुषः पिता मनसा हि धीरो घृतमेन अजनन्नं नामाने यदेदन्तादृशं तपोर्वा आदित्या वा पृथिवी अप्रथिताम् विश्वकर्मा विमानाद्विहाय दाता वेदाता पारमोदसंरक तेषामिष्टानि समिषामादन्ते तत्र सप्तर्षेन् पर एकमाहो नः पिता जनिता यो वेदाता धामानि वेदभुवनानि विश्वा यो देवानान्नामधा एक एव तज्ञासं प्रश्नं भुवनायन्त्यन्या त आयजं तद्रवेण समस्मार्षयः पूर्वे जरितारो न भूनाम् असोर्ते सोर्ते रजसि निषत्य भूतानि समगृह्णन्निमाने परो दिवा परयेण पृथिव्या परो देवेभिरसोरैर्यदस्ते तज्ञस्वद्गर्भं प्रथमं दध्य आपो यत्र देवाः समपश्यन्त पूर्वे तमेद्गर्भं प्रथमं दध्य आपो यत्र देवाः समगच्छन्त विश्वे अजस्य नाभा अध्यकमर्पेत यस्मिन् विश्वानि भुवनानि तस्थः मतं वेदाधय इमा जजानान्यद्विष्मागमन्तारं बभूव हारेण प्रावृता जल्प्या च सुतृप उग्धशासश्चरन्ते विश्वकर्माह्यजनिष्ठदेव आदिव्यं भर्वो अभवद्वितीयः तृतीयः पिता जनितौषधीनामपाङ्गर्भं व्यदधात् पुरुत्रा आशुशिषाः नो वृषभो न भीमो घनक्षोभनश्चर्षणीनां सङ्क्रन्दनो निमिष एकवीरशतज्ञसेना अजयत्साकमिन्द्राः सङ्क्रन्दनेनानिमिषेण जिष्णुना युत्कारेण दुश्चवनेन धृष्णुना तदिन्द्रेण जयत तत्साहध्वयुधो नरयिषो हस्तेन कृष्णा स यशो हस्ते सनेशङ्ग्यभर्वशे सज्ञ स्रष्टा स युध इन्द्रो गणेन सज्ञसृष्टजत्सोमपाबाहुषद्युग्रधन्वा प्रतिहिताभिरस्ता बृहस्पते परेदीयारथ नरक्षोः मित्रा अपबाधमानः
प्रभञ्जन् सेना प्रवृणो युधाजयन् अस्माकमेध्यवितारथानाम् बलवेज्ञायस्थवेरः प्रवेरः सहस्वान् वाजे सहमान उग्रः अभिवेव अभिसत्त्वा सहोजा वेत्रमिन्द्ररथमातिष्ठ गोविद गोत्रभेदं गोविदं वज्रबाहुञ्जयन्त मज्मप्रमृणन्त मोजसा किमग् स जात अनो वीरयध्वमिन्द्रज्ञ सखायो अनोसज्ञरभध्वम् अभिगोत्राणि सहसा जाहमानो दयो वीरशतमन्योरिन्द्राः दोश्च वनः प्रदनाशाळभ्योऽस्माकज्ञ सेना अवतु प्रयुत्सो इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा यज्ञः पुरयेतु सोमाः देवसेनानामभिभञ्जतेनाञ्जयन्तेनां मरुतोऽयन्त्वग्रम् इन्द्रस्य वृष्णावरुणस्य राज्ञा आदित्यानां मरुताग्निशब्द उग्रम् महामानसां भवनच्यवानां घोषो देवानां जयतामुदस्थात् उद्भर्षयमघवन्नायोधान् उत्सत्त्वानां मामकानां मनाग्नेसे उद्भ्रत्राहं वाजेनान्यद्रथानां जय जयदायन्तो घोषाः अस्माकमिन्द्रसमृतेषु ध्वजेष्वस्माकं या विषावस्ता जायन्तो अस्माकं वीरा उत्तरे भवन्त्वस्मा ओ देवा अवदाहवेषु अमेषां चित्तं प्रातिलोभयन्ते गृहाणाङ्गान्यप्ये परेः अभिप्रेहि निर्दाहहृत्वशोके रन्देन मित्रास्तमसा सचन्ताम् अवसृष्टा परापदशरव्य ब्रह्मसज्ञषिते गच्छामित्रान् प्रपद्यस्व मामेषां कञ्चनोच्छेषः प्रेताजयदानर इन्द्रो वशर्मा यच्छतो उग्रावस्वन्द्वबाहवो नाधृष्या यथा सथा असौव्यासेनामरुतः परेषामभ्ययितेन ओजसा स्पर्धमानाम् ताङ्गोहतमसा पौव्रतेन ताङ्गोहतमससा ताङ्गोहतमसा पवर्ते यथा अन्यो अन्यन्न जानन् यत्र बाणाः सम्पदन्ति कुमारविशिखा एव तन्न इन्द्रो बृहस्पतिरदेते शर्मा यच्छतु विश्वाः शर्मा यच्छतु वर्माणि ते वर्माणाच्छादयामि सोमस्त्वा राजा मृतेनानो वस्ताम् पुरोर्वरेयो वरुणस्ते कृणोतु जयं दन्त्वानो देवामादन्तु उदेहनमुत्तरान्नयाग्नेघृतेनाहुता कायस्पोषेण सज्ञासृज प्रजया जबहं क्रुद्धि इन्द्रेमं प्रातरान्नायस जातानामसद्वशी समेनं वर्चसा सृज देवानां भागदा आसत् यस्य कुर्मो गृहे हविस्तमग्नवर्धया त्वं तस्मै देवा अधिब्रवन्नयं च ब्रह्मणस्पतेः उदत्वा विश्वे देवा अग्नेपरं दुचित्तेभिः स नो भव शिवस्त्वज्ञ सुप्रदेको विभावसः
पञ्चदिशो देवेर्यज्ञमवन्तो देवी तपामादन्द्वर्मतिं बाधमानाः रायस्पोषे यज्ञपतिमा भजन्ते रायस्पोषे अधि यज्ञास्थात् समेध्ये अग्ना अधिमामहन उग्धपत्रयेभ्यो गृभीतः तप्तं धर्मं परिगृह्यायजन्तोर्जायद्यज्ञमयजन्त देवाः देव्याय धर्त्रजोत्रे देवश्रे श्रीमाना शतपयाः परिगृह्य देवा यज्ञमायन् देवा देवेभ्यो अध्वर्यन्तो अस्थः वेतज्ञ हविष्यमितज्ञ शमिता यजध्वे तुरेयो यज्ञायत्र हव्यमेते ततो वाका आशिषो न जुषन्ताम् सूर्यरश्मिर्हरे केशः पुरस्तात् सविता ज्योतिरुदयाम् अजस्रं तस्य पूषा प्रसवे याति विद्वान् सम्पश्यन् विश्वा भुवनानि गोपाः इमान एष दिवो मध्य आस्तापप्रिवान् रोदसे अन्तरिक्षं स विश्वाचेरभिचक्रे घृताचेरन्तरा पूर्वमपारञ्च केतुम् उक्षा समुद्रो अरुणस्व पर्णः पूर्वस्य योनिं पितुराविवेश मध्ये दिवो निहेतः पृष्णिरश्मा विचक्रमे रजसस्पात्यन्तौ इन्द्रं विश्वाविवृधन् समुद्रव्याच सङ्गिराः रचेतमग्ररचेनां वाजनाज्ञसत्पातिं पतिं देवहोर्यज्ञः च वक्षत्सुम्नहोर्यज्ञः च वक्षत् यक्षादग्निर्देवो देवा च वक्षत् वाजस्य मा प्रसव उद्ग्राभेणोदग्रभेत् अधा सपत्नानिन्द्रो मे निग्राभेणाधरां अकः उद्ग्राभञ्च निग्राभञ्च ब्रह्मदेवा अविवृधन् अधा सपत्नानिन्द्राग्ने मे विशोचेनान्यस्यताम् क्रमध्वमग्निनानाकमुख्यज्ञहस्तेषु बिभ्रतः दिवस्पृष्टज्ञ स्वर्गत्वा मिश्रा देवेभिराध्वम् प्राचे मनोप्रदेशं प्रेहे विद्वानग्नेरग्न पुरा अग्निर्भवेह विश्वा आशादीद्या न विभाष्योर्जन्नादेहे द्विपदे चतुष्पदे पृथिव्या अहमुदन्तरिक्षमारोहमन्तरिक्षाद्दिवमारोहम् दिवो नाकस्य पृष्ठात् स्वर्ज्योतिरगामहम् स्वर्यन्तो नापेक्षन्त आद्याज्ञरोहं दिरोदसे यज्ञय विश्वतोद्धारज्ञसु विद्वाज्ञसोमिते निरे अग्ने प्रह प्रथमो देवयताञ्चक्षदेवानामुतमर्त्यानाम् यक्षमाणा भृगोभिः सजोषा स्वर्यन्त यजमाना स्वस्ति तत्तोषा सा समानसा विरोधापयेते शिशुमेकज्ञसमेचे या भाक्षामादुक्त्वा अन्तर्विभाति देवा अग्निं धारयन्द्रविनोदोः अग्ने सहस्राक्षशतमूर्धं छदन्ते प्राणाः सहस्रं यानाः त्वज्ञसाहस्रस्य राय एषिष तस्मै ते विधेमवाजाय स्वाहा स्वपर्णासि गरुत्मान् पृष्ठे पृथिव्यास्य भासान्तरिक्षमा प्रणज्योतिष दिवमुत्तभानतेजसा तेष उद्गृह्य
आजुह्वानः सुप्रत्येकः पुरस्तादग्ने स्वयोनिमासेद साध्वया अस्मिन् सधत्थ अध्युत्तरस्मिन् विश्वे देवाय च मानश्च सेदतः ताग्रसावितुर्वरेण्यस्य चित्रामाहं वृणे स्वमतिं विश्वजन्याम् यामस्य कन्वो अदोहत्प्रपेनाग्रसहस्रधारां पयसा महेन्द्राम् विधेमाते परमे जन्मन्नग्ने विधेमस्तमैरवर सधत्थे यस्मात् योनेरुदारे धाय चेतं व्रत अवेग्नेषे जुहुरे समिद्धे प्रद्धो अग्नेदेः पुरो नोजस्रया सोर्म्याय वेष्ठा त्वाग्नेशस्पन्द उपायन्ति वाजाः अग्नेतमद्याश्वन्नस्तोमे क्रतुं न भद्रग्रहृदिस्पृशम् विद्यामादोहेः चित्यञ्जुहोमि मनसा घृतेन यथा देवा इहागमन् वेदिहोत्रार्तावृधाः पद्य विश्वस्य भूमानो जुहोमे विश्वकर्मण विश्वाहादाभ्यग्हविः सप्तते अग्ने सविधः सप्तजिह्वा सप्तर्षय सप्तधाम प्रियाणे सप्तहोत्रा सप्तधात्वा यजन्ते सप्तयोनिराप्रणस्व घृतेन स्वाहा शुक्रज्योतिश्च चित्रज्योतिश्च सत्यज्योतिश्च ज्योतिष्माग्रश्च शुक्रश्च ऋतपाश्चात्यग्रहाः एद्रञ्चान्याद्रञ्च सद्रञ्च प्रते सद्रञ्च मितश्च सम्मेतश्च सभाराः ऋतजिच्च सत्यजिच्च सेनजिच्च सुषेणश्च अन्ते मित्रश्च दूरे अमित्रश्च गणः ऋतश्च सत्यश्च ध्रुवश्च धरुणश्च धर्ता च विधारयः एदृक्षास एतादृक्षास ओषुणः सदृक्षास प्रति सदृक्षास एतना नितासश्च सम्मेतासो नो अद्य सभारसो मरुतो यज्ञ अस्मिन् स्वतः वाग्नश्च प्रघासी च सान्तपनश्च गृहमेधि च त्रेले च शाके च अज्येषे इन्द्रं देवेर्विशो मरुतो नो वर्त्मानो भवन्यथेन्द्रं देवेर्विशो मरुतो नो वर्त्मानो भवन् एवमिमं यजमानं देवेश्च विशो मानुषेश्चानो वर्त्मानो भूयासुः ओम विष्मः यः च नः द्वेष्टि तं वः जम्भे दधामि आयोः त्वा सदने सादयामि अवतः छायायाम् नमः समुद्राय नमः समुद्रस्य चक्षसे परमेष्ठी त्वा सादयतु दिवः पृष्ठे व्यचस्वतीं प्रथस्वतीं विभूमतीमिति विभूमतीं प्रभूमतीमिति प्रभूमतीं परिभूमतीमिति परिभूमतीं दिवं यच्छा दिवं दृगंहा दिवं हिगंसीः विश्वस्मै प्राणायेति प्राणाय अपानायेत्यप अनाय व्यानायेति वि अनाय उदानायेत्युत अनाय प्रतिष्ठाय इति प्रतिष्ठायै चरित्राय सूर्यः त्वा अभीति पातो मह्या स्वस्त्या छर्दिशा शन्तमेनेति शन्तमेनातया देवतया अङ्गिरस्वत् ध्रुवा सीदा प्रोथत् अश्वः नायवसे अविश्यन् यदा महः संवरणादिति
वरनात् व्यस्थादिति वि अस्थात् आत् अस्यावातः अन्विति वाति शोचिः अधा स्म ते व्रजनं कृष्णम् अस्ति अग्निः मूर्धा दिवः ककुत् पतिः पृथिव्याः अयम् अपां प्रेतागुंसि जिन्वति त्वाम् अग्ने पुष्करात् अधीति अथर्वा निरति अमन्थता मूर्धः विश्वस्य वाघतः अयम् अग्निः सहस्रिणः वाजस्य शतिनः पतिः मूर्धा कविः रयीणाम् भुवः यज्ञस्य रजसः च नेता यत्र नियुद्भिरिति नियुतभिः सचसे शिवाभिः दिवि मूर्धानं दधिषे सुवर्षामिति सुवः साम् जिह्वाम् अग्ने चकृषे हव्यवाहमिति हव्यावाहम् अबोधि अग्निः समिधेति सम् इध अजनानाम् प्रतीति धेनुम् इव आयतीमित्या आयतीम् उषासम् यह्वाः इव प्रेति वयाम् उज्जिहाना इत्युत जिहानाः प्रेति भानवः सिस्रते एनाकम् अच्छा अवोचामा कवये मेध्याय वचः वन्दारो वृषभाय वृष्टे गविष्ठिरः नमसा स्तोमम् अग्नौ दिवि इव रुक्मम् उर्व्यञ्चम् अश्रेत् जनस्य गोपा इति गोपाः अजनिष्टा जागृभिः अग्निः सुदक्ष इति सुदक्षः सुविताय नव्यसे घृतप्रतीक इति घृता प्रतीकः बृहता दिवि स्पृशेति दिवि स्पृशा द्युमदिति द्युमत् वीति भाति भरतेभ्यः शुचिः त्वाम् अग्ने अङ्गिरसः गुहा आहितम् अन्विति अविन्दन् शिश्रियाणम् वने वन इति वने सह जायसे मध्यमानः सहः महत् त्वाम् आहुः सहसः पुत्रम् अङ्गिरः यज्ञस्य केतुम् प्रथमम् पुरोहितमिति पुरोहितम् अग्निम् नरः त्रिशधस्थ इति त्रिसधस्थे समिति इन्धते इन्द्रेण देवैः सरथमिति सारथम् सह बर्हिषि सीदत् नीति होता यजताय सुक्रतुः त्वाम् चित्रश्रवस्तमेति चित्रश्रवः तमाहवन्ते विक्षुजन्तवः शोचिष्के शमिति शोचिः केशम् पुरुप्रियेति पुरुप्रिया अग्ने हव्याय बोढवे सखायः समिति वः सम्यञ्चम् इषम् स्तोमम् च अग्नये परिशिष्ठाय क्षितीनाम् ऊर्जः नप्रे सहस्वते सगम् समिति सम् इत युवसे वृषन् अग्ने विश्वानि अर्यः इडः पदे समिति इध्यसे सह नः वसूनि एति भरा एना वः अग्निम् नमसा ऊर्जः नपातम् एति हुवे प्रियं चेतिष्ठम् अरतिम् स्वध्वरमिति सो अध्वरम् विश्वस्य दूतम् अमृतम् सह योजते अरुषः विश्वभोजसेति विश्वभोजसा सह दुद्रवत् स्वाहुत इति सु आहुतः सुब्रह्मेति सुब्रह्मा यज्ञः सुशमीति सुशमी वसूनां देवं राधः जनानाम् उदिति अस्या शोचिः अस्थात् आजुह्वानस्येत्य आजुह्वानस्य मीढुषः उदिति धूमासः अरुषासः दिवि स्पृश इति दिवि स्पृशः समिति अग्निम् इन्धते नरः इन्द्रेण देवैः सरथमिति सारथम् सह बर्हिषि सीदत् नीति होता यजथाय सुक्रतुरिति सुक्रतुः त्वाम् चित्रश्रवस्तमेति चित्रश्रवः तमाहवन्ते विक्षुजन्तवः शोचिष्के शमिति शोचिः केशम् पुरुप्रियेति पुरुप्रिया अग्ने हव्याय बोढवे सखायः समिति वः सम्यञ्चम् इषम् स्तोमम् च अग्नये परिशिष्ठाय क्षितीनाम् ऊर्जः नप्त्रे सहस्वते सगम् समिति सम् इत युवसे वृषन् अग्ने विश्वानि अर्यः
वसूनां देवं राधः जनानाम् उदुति अस्या शोचिः अस्थात् आजुह्वानस्येत्य आजुह्वानस्य मेढुषः उदुति धूमासः अरुषासः दिवि स्पृश इति दिवि स्पृशः समिति अग्निम् इन्धते नरः अग्ने वाजस्य गोमत इति गोमतः ईशानः सहसः यहो इति अस्मे इति धेहि जातवेद इति जातवेदः महीश्रवः सः इदानः वसुः कविः अग्निः ईडेन्यः गिरा रेवत् अस्मभ्यमित्यस्माभ्यम् पूर्वणीकेति पुरु अनीकादिदिः क्षपः राजन् उतात्मना अग्ने वस्तोः उत उषसः सः तिग्मजम्भेति तिग्मा जम्भा रक्षसः दः प्रति एति ते अग्ने इधीमहि द्युमन्तमिति द्युमन्तं देवा अजरं यत् हा स्यात् पणीयसि समिदिति सम् इत दीदयति द्यवि इषम् स्तोतृभ्य इति स्तोतृभ्यः एति भरा एति ते अग्ने ऋचा हविः शुक्रस्य ज्योतिषः पते सुश्चन्द्रेति सुचन्द्रादस्मा विष्पते हव्यवाडिति हव्यवाट् तुभ्यं भूयते इषं स्तोतृभ्य इति स्तोतृभ्यः एति भरा उभे इति सुश्चन्द्रेति सुचन्द्रात् सर्पिषः दर्पि इति श्रीनीशे आसनि उतो इति नः उदिति पुपूर्याः उक्थेषु शवसः पते इषं स्तोतृभ्य इति स्तोतृभ्यः एति भरात् अग्ने एतम् अद्य अश्वं न स्तोमैः कर्तुं न भद्रं हृदि स्पृशमिति हृदि स्पृशं हृद्यामात ओहैः अध हि अग्ने कर्तोः भद्रस्य दक्षस्य साधोः रथिः ऋतस्य बृहतः बभूथ आभिः ते अद्य गीर्भिः गृह्णन्तः अग्ने दाशे मा प्रेति ते दिवः न स्तनयन्ति शुष्मा आह एभिः नः अर्कैः भव नः अर्वान् सुवः न ज्योतिः अग्ने विश्वेभिः सुमना इति सोमना आह अनीकैः अग्निं होतारं मन्ये दास्वन्तं वसोः सूनुं सहसः जातवेदसमिति जातवेदसं विप्रं न जातवेदसमिति जातवेदसं यः ऊर्ध्वयात् स्वध्वर इति सो अध्वरः देवः देवाच्या कृपा घृतस्य विभ्राष्टिमिति विभ्राष्टिम् अन्विते शुक्रशोचिष इति शुक्रशोचिषः आजुह्वानस्येत्य आजुह्वानस्य सर्पिषः अग्ने त्वं नः अन्तमः उत त्राता शिवः भव वरूथ्यः तं त्वा आशोचिष्ठादिदिवः सुम्नाय नूनम् ईमहे सखिभ्य इति सखिभ्यः वसुः अग्निः वसुश्रवा इति वसुश्रवाः अच्छा नक्षीद्युमत्तम इति द्युमत्तमः रयिं दाः इन्द्राग्निभ्यामिति इन्द्राग्निभ्यां त्वा आसयुजेति सा युजा आयुजा युनज्मे आघाराभ्यामित्या आघाराभ्यां तेजसा वर्चसा उक्थेभिः स्तोमेभिः छन्दोभिरिति छन्दःभिः रय्यै पोषायात् स जातानामिति सा जातानां मध्यमस्थेयायेति मध्यमस्थेयाय मया त्वा आसयुजेति सा युजा आयुजा युनज्मि अम्बा दुला नितत्निरिति नितत्निः अभ्रयन्ति मेघयन्ति वर्षयन्ति चुपुणीका नाम असि प्रजापतिनेति प्रजापतिना त्वा विश्वाभिः धीभिः उपेति दधामि पृथिवी उदपुरमित्युदापुरम् अन्नेन विष्टा मनुष्याः ते गोप्तारः अग्निः वियत्त इति वियत्तः अस्यां ताम् अहं प्रतिपद्ये सा मे शर्मा च वर्मा च अस्तु अधिद्यौरित्यधिद्यौः अन्तरिक्षं ब्रह्मणा विष्टा मरुतः ते गोप्तारः
वायुः वियत्त इति वियत्तः अस्यां ताम् अहं प्रतिपद्ये सा मे शर्मा च वर्मा च अस्तु द्यौः अपराजितेत्यपराजिता अमृतेन विष्टा आदित्याः ते गोप्तारः सूर्यः वियत्त इति वियत्तः अस्यां ताम् अहं प्रतिपद्ये सा मे शर्मा च वर्मा च अस्तु बृहस्पतिः त्वा आसादयतो पृथिव्याः पृष्ठे ज्योतिष्पतिं विश्वस्मै प्राणायेति प्राणाय अपानायेत्यपानाय विश्वं ज्योतिः यच्छ अग्निः ते अधिपतिरित्यधिपतिः विश्वकर्मेति विश्वकर्मा त्वा आसादयतो अन्तरिक्षस्य पृष्ठे ज्योतिष्पतिं विश्वस्मै प्राणायेति प्राणाय अपानायेत्यपानाय विश्वं ज्योतिः यच्छ वायुः ते अधिपतिरित्यधिपतिः प्रजापतिरिति प्रजापतिः त्वा आसादयतो दिवः पृष्ठे ज्योतिष्पतिं विश्वस्मै प्राणायेति प्राणाय अपानायेत्यपानाय विश्वं ज्योतिः यच्छ परमेष्ठी ते अधिपतिरित्यधिपतिः पुरोवात सनिरिति पुरोवात सनिः असि अभ्रसनिरित्यभ्रसनिः असि विद्युत् सनिरिति विद्युत् सनिः असि स्तनयित्नो सनिरिति स्तनयित्नो सनिः असि वृष्टिसनिरिति वृष्टिसनिः असि अग्नेः यानि असि देवानाम् अग्नेयानीत्यग्ने यानि असि वायोः यानि असि देवानाम् वायो यानीति वायो यानि असि अन्तरिक्षस्य यानि असि देवानाम् अन्तरिक्षयानीत्यन्तरिक्ष यानि असि अन्तरिक्षम् असि अन्तरिक्षाय त्वा सलिलाय त्वा आसर्णिकाय त्वा सतीकायेति सातीकाय त्वा आकेताय त्वा प्रचेतस इति प्रचेतसे त्वा विवस्वते त्वा दिवः त्वा ज्योतिषे आदित्येभ्यः त्वा रुचे त्वा रुचे त्वा भासे त्वा ज्योतिषे त्वा यशोदामिति यशः दां त्वा यशसि तेजोदामिति तेजः दां त्वा तेजसि पयोदामिति पयः दां त्वा पयसि वर्चोदामिति वर्चः दां त्वा वर्चसि द्रविणोदामिति द्रविणः दां त्वा द्रविणे साधयामि तेन ऋषिना तेन ब्रह्मणा तया देवतया अंगिरस्वत् ध्रुवा सीदा भूयस्कृदिति भूयः कृत असि वरिवस्कृदिति वरिवः कृत असि प्राची असि ऊर्ध्वा असि अन्तरिक्षसदित्यन्तरिक्षासत् असि अन्तरिक्षे सीदा अप्सुषदित्यप्सुसत् असि श्येनसदिति श्येनसत् असि गृध्रसदिति गृध्रासत् असि सुपर्णसदिति सुपर्णसत् असि नाकसदिति नाकसत् असि पृथिव्याः त्वा द्रविणे साधयामि अन्तरिक्षस्य त्वा द्रविणे साधयामि दिवः त्वा द्रविणे साधयामि दिशां त्वा द्रविणे साधयामि द्रविणोदामिति द्रविणः दां त्वा द्रविणे साधयामि प्राणमिति प्राणं मे पाहि अपानमित्यपानं मे पाहि व्यानमिति विअनं मे पाहि आयुः मे पाहि विश्वायुरिति विश्वा आयुः मे पाहि सर्वायुरिति सर्व आयुः मे पाहि अग्ने यत् ते परं हृत नाम तौ एति समितिरभावहै पाञ्चजन्येष्विति पाञ्चजन्येषु अपीति एधि अग्ने यावा आह अयावाः एवा आह उमा आह शब्दः सगरः सुमेक इति सुमेकः अग्निना विश्वासात् सूर्येण स्वराडिति स्वराट् कृत्वा शचीपतिः பத்மாவத்யே நமோ நமஹ. பக்தர்களே, இந்த தாயாருடைய
திரு கல்யாண மகோத்சவத்திலே ரக்ஷா பூஜை, அக்னி பிரதிஷ்ட ஹோம காரியங்களை சேவித்தோம். இப்போது அர்ச்சகர் சுவாமி அந்த மாங்கல்யங்களுக்கு பூஜை செய்து கொண்டிருக்கிறார். நமஸ்தேஸ்து கருடாரூடே கோலாசுர பயங்கரி சர்வ பாபஹரே தேவி மகாலட்சுமி நமோஸ்துதே என்று அந்த தாயாரை நாம் சேவிக்கும் பொழுது அனைத்து துஷ்ட சக்தியையும் போக்கும் பயங்கரி, அனைத்தும் அறிந்தவளே, அனைத்தையும் கொடுப்பவளே, அனைத்து துக்கங்களையும் போக்கும் மகாலட்சுமியை உனக்கு நமஸ்காரம் என்று இரு கரம் கூப்பி அந்த பத்மாவதி தாயாரை சேவிப்போம். முதலில் அந்த மாங்கல்யங்களை மஞ்சள் நீரில் சுத்தி பண்ணி அர்க்யம், ஷோடச உபச்சாரம் போன்ற பூஜையை செய்து கொண்டிருக்கிறார் அர்ச்சகர் சுவாமி. இதோ யானை இருபுறமும் அந்த தாயாருக்கு அபிஷேகம் செய்வது போல காட்சி தருகிறது அல்லவா. அந்த மாங்கல்யங்களுக்கு அர்ச்சகர் சுவாமி மஞ்சளாலும் குங்குமத்தாலும் மற்றும் புஷ்பத்தாலும் அதை பூஜித்து பின்பு அந்த பகவான் முன்பு வைத்து பின்பு அவரது தேவியான அந்த மகாலட்சுமி தாயாருக்கு, அந்த பத்மாவதி தாயாருக்கு அந்த திரு மாங்கல்யங்களை சமர்ப்பிப்பார் அர்ச்சகர் சுவாமி. பக்தர்களே, நாமும் அந்த மகாலட்சுமியை இரு கரம் கூப்பி கண் குளிர சேவிப்போம். சர்வ மங்கள மாங்கல்யே சிவே சர்வார்த்த சாதக்கியே சரண்யே திரையம்பக்கே கௌரி நார் மகாலட்சுமி என்று அந்த பத்மாவதி தாயாரை இரு கரம் கூப்பி இந்த வெள்ளிக்கிழமை அன்று அந்த நன்னாளிலே அந்த பத்மாவதி தாயாரை சேவிப்போம். பத்மாவதி தாயார் திருச்சானூரில் கடலில் அபிஷுத இத்யபீதுதஹ அபூதபா இத்யபூதபாஹ ஆதூயமான இத்யாதூயமானஹ வாயுஹ பூயமானஹ மித்ரஹ க்ஷீரஸ்ரீரிதி க்ஷீராஸ்ரீஹ மந்தி சக்துஸ்ரீரிதி சக்துஸ்ரீஹ வைஸ்வதேவ இதி வைஸ்வதேவஹ உன்னீத இத்யுத் நீதஹ ருத்ரஹ ஆஹுத இத்யாஹுதஹ வாயுஹ आवृत्त इत्यावृत्तः नृचक्षा इति नृचक्षाः प्रतिख्यात इति प्रतिख्यातः भक्षः आगत इत्यागतः पितॄणां नाराशगंसः असुः आत्तः सिन्धुः अवभृथमित्यवभृथम् अवप्रयन्नित्यवप्रयन् समुद्रः अवगत इत्यवगतः सलिलः प्रप्लुत इति प्रप्लुतः सुवः उदृचमित्युतुर्चं यतः कृत्तिकाः नक्षत्रम् अग्निः देवता अग्नेः रुचः स्था प्रजापतेरिति प्रजापतेः धातुः सोमस्य रुचे त्वा आरुचे त्वा आद्युते त्वा भासे त्वा आज्योतिषे त्वा संज्ञानं विज्ञानं प्रज्ञानं जानदभिजानत् संकल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लुप्तं क्लुप्तं श्रेयो वसीय आयत् सम्भूतं भूतं चित्रः केतुः प्रभानाभान् सम्भान् ज्योतिष्पागस्तेजस्वानातपद्यस्तपन्नभिस्तपन् रोचनो रोचमानः शोभनः शोभमानः कल्याणः
నక్షత్రం ప్రజాపతిరితి ప్రజాపతిః దేవతా మృగశీర్షమితి మృగశీర్షం నక్షత్రం సోమః దేవతా ఆర్ద్రా నక్షత్రం రుద్రః దేవతా పునర్వసు ఇతి పునః వసు నక్షత్రం అదితిః దేవతా దిశ్యః నక్షత్రం బృహస్పతిః దేవతా ఆశ్లేష ఇత్యాశ్లేషాః నక్షత్రం సర్పాః దేవతా మఘాః నక్షత్రం పితరః దేవతా ఫల్గుని ఇతి నక్షత్రం అర్యమా దేవతా ఫల్గుని ఇతి నక్షత్రం భగః దేవతా హస్తః నక్షత్రం సవితా దేవతా చిత్రా నక్షత్రం ఇంద్రః దేవతా స్వాతి నక్షత్రం వాయుః దేవతా విశాఖే ఇతి విశాఖే నక్షత్రం ఇంద్రాగ్ని ఇతి ఇంద్ర అగ్ని దేవతా అనురాధ ఇత్యనురాధాః నక్షత్రం మిత్రః దేవతా రోహిణీ నక్షత్రం ఇంద్రః దేవతా విచృతావితి విచృతౌ నక్షత్రం పితరః దేవతా అషాఢాః నక్షత్రం ఆపః దేవతా అషాఢాః నక్షత్రం విశ్వే దేవాః దేవతా శ్రోణా నక్షత్రం విష్ణుః దేవతా శ్లవిష్ఠాః నక్షత్రం వసవః దేవతా శతభిషగితి శతాభిషక్ నక్షత్రం ఇంద్రః దేవతా ప్రోష్ఠపదా ఇతి ప్రోష్ఠపదాః నక్షత్రం అజః ఏకపాదిత్యేకపాత్ దేవతా ప్రోష్ఠపదా ఇతి ప్రోష్ఠపదాః నక్షత్రం అహిః బుద్ధియః దేవతా రేవతి నక్షత్రం పూషా దేవతా అశ్వయుజావిత్యశ్వాయుజౌ నక్షత్రం అశ్వినౌ దేవతా అపభరణీరిత్యపభరణీః నక్షత్రం యమః దేవతా यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तवैशीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा पूर्णा पश्चात् यत् ते देवाः अदधुः ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ